ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र ऊनचत्वारिंशः पाठः गतपाठः प्रवृत्तः। तस्मिन् ऊनचत्वारिंशे पाठे अस्माभिः न बहुव्रीहौ इति सूत्रमादाय विचारः कृतः। तत्सूत्रमादाय च विचारः क्रियमाणः वर्तते। सूत्रस्य बहुव्रीहौ चिकीर्षिते सर्वनामसंज्ञा न स्यात् इति एवं विशिष्टः कश्चन अर्थः भवति। बहुव्रीहौ सर्वादीनि सर्वनामानि न स्युः इति यः अर्थः प्रतीयमानः वर्तते, तावत एव अर्थस्य स्वीकारे तु तत्र सूत्रस्य अपेक्षा एव न स्यात्। समुज्ञोपसर्जने भूतास्तु न सर्वादयः इति वचनानुरोधेन ततः तत्र लौकिकविग्रहवाक्यं मूले एव उपस्थापयन् ग्रन्थकारः सिद्धान्तं प्रतिपादितवान्। त्वकं पिता यस्य सः त्वत्कपितृकः, अहकं पिता यस्य सः मत्कपितृकः। ततः अनन्तरम् इह समासात् प्रागेव प्रक्रियावाक्ये सर्वनामसंज्ञा निषिध्यते। नाम प्रक्रियावाक्ये एव अत्र सर्वनामसंज्ञायाः निषेधः उच्यते। अन्यथा लौकिकविग्रहवाक्ये इव तत्रापि अकच प्रवर्तेत। नाम अलौकिकविग्रहवाक्ये अपि इत्यर्थः। नाम यथा लौकिकविग्रहवाक्ये अकच श्रूयमाणः वर्तते त्वकम् अहकम् इत्यादौ, तद्वद् अलौकिकविग्रहवाक्ये अपि प्रवर्तेत। ततः सः समासेऽपि श्रूयेत। नाम सः अकच समासेऽपि श्रूयेत। तस्मात् त्वकत्पितृकः मकत्पितृकः इति अकचसहितानि अनिष्टानि रूपाणि स्युः। यद्यपि अस्माकं तु कप्रत्यययुक्तानि एव रूपाणि तत्र अपेक्षितानि भवन्ति, त्वत्कपितृकः मत्कपितृकः इति। अतः अकचः अपवादः कप्रत्ययः एव तत्र निष्पन्ने समस्तपदे श्रूयेत। तदर्थं तत्र अलौकिकविग्रहवाक्यदशायामेव प्रातिपदिक तत्र सर्वनामसंज्ञायाः निषेधः उच्यते। तत्र दृष्टान्तमपि दत्तम्। अतिक्रान्तः भवकन्तम् अतिभवकान् इतिवत्। यथा तत्पुरुषे अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति वार्तिकसन्दर्भे एतादृशप्रयोगः अस्माभिः यः दृश्यते, अतिक्रान्तः भवकन्तम् इति लौकिकविग्रहवाक्यं तत्र वर्तते। तत्र भवकत् अम् अति इति अलौकिकविग्रहवाक्ये अपि अकच भवति। तत्र श्रूयमाणः अकच अतिभवकान् इति निष्पन्ने रूपे प्रथमाविभक्तेः एकवचनान्तं यद्रूपं तस्मिन् निष्पन्ने रूपे अपि तस्य प्रवृत्तिः भवति इत्यर्थः। सः अकच तत्रापि श्रूयते। कुतः? यतः तत्र लौकिकविग्रहवाक्यवेलायामेव अकचः निषेधः नास्ति। एवं खलु? अलौकिकविग्रहवाक्ये अपि अकचः निषेधः नास्ति। अकचः प्रवृत्तिः कुतः? सर्वनामसंज्ञायाः कारणात्। सर्वनामसंज्ञायाः निषेधः नास्ति। लौकिकविग्रहवाक्ये अपि अलौकिकविग्रहवाक्ये अपि सर्वनामसंज्ञायाः निषेधः नास्ति।
तर्हि निषेधः नास्ति यदि, तर्हि अकच् भवत्येव। कप्रत्ययस्य अपवादभूतः एषः अकच् तत्र भवत्येव इति। अतः तस्य यथा अलौकिकविग्रहवाक्ये लौकिकविग्रहवाक्ये वा श्रवणं तद्वत् निष्पन्ने रूपे अपि श्रवणं भवति। तद्वद् अत्रापि भवेत् इत्यर्थः। इतिवत् इति कथयति। नाम तद्वद् अत्र नाम युष्मद् क अस्मद् क इति कप्रत्ययः, परन्तु यदि सर्वनामसंज्ञायाः निषेधः नोच्येत तर्हि अलौकिकविग्रहवाक्ये अपि अकचः प्रवृत्तिः स्यात्। सा च अकच् निष्पन्ने रूपे अपि श्रूयेत। तस्मात् त्वकत्पितृकः मकत्पितृकः इति अनिष्टं रूपं स्यात्। तत्तु नापेक्षितम् इति कृत्वा तत्र उच्यते यत् अत्र नाम सर्वनामसंज्ञायाः निषेधकारणात् अलौकिकविग्रहवाक्ये एव कप्रत्ययः अर्हतां भजते। अतः तस्य निष्पन्ने रूपे अपि तस्य एव श्रवणं भवति। त्वत्कपितृकः मत्कपितृकः इत्येवम् इष्टानि रूपाणि लभ्यन्ते। तत्र व्याख्यात्रा केचन विशिष्टाः विचाराः आरब्धाः। यद्यपि एतावता तत्र व्याख्यायाम् अस्माभिः गतपाठस्य अन्ते मूले यद्दृष्टान्तं दत्तं, किम् अतिक्रान्तः भवकन्तम् अतिभवकान् इति वद्, तद्दृष्टान्तसम्बद्धा एव चर्चा एतावता कृता वर्तते। यद्यपि अग्रेपि सम्बद्धैव चर्चा वर्तते, परन्तु साक्षात् मूले यः विषयः उक्तः तमादाय एतावत्पर्यन्तं विषयम् उक्तवान् अस्ति। तत्र अस्माभिः गतपाठस्य पङ्क्तयः इत्थं पठिताः। तत्र समासदशायां भवच्छब्दार्थस्य सोपसङ्क्रान्तार्थान्तरप्रधानतया उपसर्जनत्वेऽपि अलौकिकविग्रहदशायां भवच्छब्दस्य अनुपसर्जनत्वात् सर्वनामत्वे सति प्रवृत्तः अकच् अतिक्रान्तः भवगन्तम् इति लौकिकविग्रहवाक्ये अतिभवगान् इति समासे च अनुवर्तते। लौकिकविग्रहदशायां भवच्छब्दस्य उक्तरीत्या अनुपसर्जनत्वात् समासे तस्य उपसर्जनत्वेऽपि योनिभूत अलौकिकविग्रहदशायां प्रवृत्तस्य अकचो निवर्तकाभावात् इति। अतः तत्र यदि तु अलौकिकविग्रहवाक्ये एव सर्वनामसंज्ञायाः निषेधः उक्तः तर्हि अकचः तत्र प्रसङ्गः एव न भवति। समीचीनम् इति कश्चन विशेषः गतपाठे पठितः। अयञ्च ऊनचत्वारिंशः पाठः अस्माकम् आसीत्। अधुना तावत् अजन्तपुल्लिङ्गप्रकरणस्यास्य चत्वारिंशः पाठः एषः अग्रे भवति तत्र आरब्धः। तर्हि तत्र अग्रे केचन विचाराः अधुना अस्माभिः श्रोतव्याः, दत्तचित्तैः श्रोतव्याः। यावच्छक्यम् अवगन्तुं यत्नो विधेयः, अन्यथा गच्छता कालेन एते विचाराः स्वतः एव स्फुटाः भवन्ति। नाम मूले अतिक्रान्तः भवकन्तम् अतिभवकान् इतिवत् एतावत् पर्यन्तम् एतावता अस्माभिः स्पष्टता कृता वर्तते। यद्यपि अत्रत्यः विचारः इतोपि न समाप्तः वर्तते। अत्र एका पङ्क्तिः इतोपि पठनीया वर्तते अग्रे। तस्याः पङ्क्तेः समन्वयनं पश्चात् करिष्यामः। सद्यः वयं व्याख्याक्रमानुसारमेव अग्रे गच्छन्तः स्मः। अग्रे कथयति, न च भवत् अम् इति अलौकिकविग्रहदशायां,
नाम उपरि यः दृष्टान्तः प्रदत्तः खलु, अतिक्रान्तो भवकन्तम् अतिभवकान् इति, तद्दृष्टान्तसम्बद्धमेव कञ्चन विशिष्टविचारं प्रस्तुवन् वर्तते अग्रे तावदेव। परन्तु मूले तु नोक्तः सः विचारः, तथापि तत्सम्बद्धम् उद्ग्रन्थस्थं च विचारं कथयन्नस्ति। किं कथयति? न च भवत् इति अलौकिकविग्रहदशायां सतः अपि अनुपसर्जनत्वस्य, एवं खलु, तस्य अनुपसर्जनत्वमस्ति। अनुपसर्जनत्वं नाम प्रधानत्वम्, उपसर्जनत्वं नाम गौणत्वम्, एवं खलु। सतः अपि उपसर्जनत्वस्य समासदशायां विनाशं प्राप्स्यमानतया, नाम तस्य प्रधानत्वं यद् वर्तते तत् समासदशायाम् अप्रधानत्वं खलु प्राप्स्यति, एवं खलु। यथा अतिभवकान् इत्यत्र अस्माभिः गतपाठे दृष्टं, विनाशं प्राप्स्यमानतया, विनाशोन्मुखत्वात्, तस्य विनाशोन्मुखता अस्ति एव खलु, नाम तस्य तस्य मुख्यत्वं गौणत्वेन परिवर्तितं भविष्यति, अर्थात् मुख्यत्वस्य अपायः, मुख्यत्वस्य विनाशो भविष्यति इत्यर्थः। विनाशोन्मुखत्वात् अकृतव्यूहपरिभाषया, अस्माभिः पूर्वं परिभाषा पठिता वर्तते एका, अकृतव्यूहाः पाणिनीयाः निमित्तं विनाशोन्मुखं दृष्ट्वा तत्कार्यं न कुर्वन्ति इत्यर्थः इति तत्र अस्माभिः पठितं। तत्र किमुदाहरणम् अस्माभिः स्वीकृतं, कथं विचारः कृतः, तस्याः परिभाषायाः च अर्थः कः इति यदि सर्वमपि भवतां बुद्धौ सद्यः वर्तते, तर्हि अत्रत्यः विचारः कदाचित् पूर्णतया अवगन्तुं शक्यः। यदि नास्ति तर्हि अपि चिन्ता नास्ति, श्रोतव्यं। यदि पूर्णतया अवगन्तव्यं तर्हि तत्र यदुदाहरणम् अस्माभिः स्वीकृतमासीत् तत्र यदि चिन्तनं क्रियते तर्हि अत्रत्यः विषयः अवगन्तुं शक्यः भवतु। नाम कथयति, विनाशोन्मुखत्वात् अकृतव्यूहपरिभाषया अलौकिकविग्रहवाक्ये अपि सर्वनामत्वात् अकच दुर्लभः, नाम अलौकिकविग्रहवाक्ये अपि तत्र सर्वनामत्वात् अकच न भविष्यति। कुतः? निमित्तं विनाशोन्मुखं दृष्ट्वा तत्कार्यं न कुर्वन्ति इत्यर्थः इति अकृतव्यूहाः पाणिनीयाः इति उक्तत्वात्, एवं खलु। कथयति, ततश्च अतिक्रान्तः भवकन्तं लौकिकविग्रहवाक्ये इति लौकिकविग्रहवाक्ये अतिभवकान् इति समासे च कथम् अकच प्रसक्तः इति दृष्टान्ता सिद्धिरिति वाच्यम् इति न च इत्यतः अस्माभिः उपरि गतपङ्क्तौ आरम्भः कृतः खलु अस्य पक्षस्य। न च इत्यस्य अन्वयः इति वाच्यम् अत्र वर्तते, अत्र तस्य सम्बन्धः वर्तते। नाम एवं न च वक्तव्यम् इति, नाम एतत् पङ्क्तिद्वये पूर्वपक्षिणा यद् उच्यमानं वर्तते, यः पक्षः उपस्थापितः वर्तते, तन्न वक्तव्यम् इति कथयति, एवं खलु। नाम अलौकिकविग्रहवाक्यदशायाम् उपसर्जनः, नाम भवत् शब्दस्य उपसर्जनत्वं भवति। समासदशायां तु तस्य उपसर्जनत्वं न भवति। समासदशायां तु तस्य तदेव तत्र भिन्नस्य एव अर्थस्य ग्रहणात् उपसर्जनत्वं न भवति। तत्पुरुषेपि तथा भवति खलु। तत्पुरुषे सर्वस्यापि उपसर्जनत्वं न भवति, परन्तु कस्यचित् एकस्य तु उपसर्जनत्वं भवत्येव, उपसर्जनत्वं भवति, कस्यचित् अनुपसर्जनत्वं भवति, वा न वा। कथयति, विनाशं प्राप्स्यमानते विनाशोन्मुखत्वात् अकृतव्यूहपरिभाषया अलौकिकविग्रहवाक्येपि सर्वनामत्वाभावात् अकच दुर्लभः। तर्हि अलौकिकविग्रहवाक्येपि सर्वनामत्वस्य अभावः स्यात् एतत् परिभाषाबलात्, वा न वा। अकृतव्यूहाः
पाणिनीयाः इति एतत् परिभाषाबलात्। ततः तदेव पुनः अग्रे नाम पुनः पठन्नस्मि स्पष्टतायै। ततश्च अतिक्रान्तः भवगन्तमिति लौकिकविग्रहवाक्ये अतिभवकान् इति समासे कथम् अकच प्रसक्तः इति दृष्टान्तासिद्धिः। नाम इत्येवं रीत्या अयं दृष्टान्तः न युज्यते, एषः दृष्टान्तः असङ्गतः इति वाच्यम् इति न च वक्तव्यं, तथा न शङ्कनीयं। कुतः अग्रे कथयति, समाधानत्वेन कथयति। किम् एवं जातीयलौकिकविग्रहवाक्ये एवं जातीयकालौकिकविग्रहवाक्ये एवं जातीयके अलौकिकविग्रहवाक्ये एवं जातीयके नाम एतादृशप्रकारके कथयति सर्वनामत्वप्रवृत्तौ, नाम सर्वनामत्वस्य प्रवृत्तौ अकृतव्यूहपरिभाषायाः अनित्यत्वेन अप्रवृत्तेः। नाम अकृतव्यूहपरिभाषा तु नित्या नास्ति, सा तु अनित्या वर्तते। अतः अनित्यत्वेन तस्याः अप्रवृत्तिः भवति, तस्याः प्रवृत्तिः न भवति। अतः चिन्ता एव न कर्तव्या, अत्र तस्याः परिभाषायाः अनित्यत्वात् प्रवृत्तिः वारणीया, तस्याः प्रवृत्तिः अत्र न भवति इति वक्तव्यम्। अतः अयं तत्र अस्य दृष्टान्तस्य असङ्गतिः नास्ति भोः, सङ्गतिरेव अस्ति इत्युच्यते। एवं खलु। अग्रे कथयति तदनित्यत्वे च, नाम एषा परिभाषा अनित्या वर्तते इति कथमुच्यते, तदेव अग्रे कथयन्नस्ति। तदनित्यत्वे च नाम तस्याः नाम अकृतव्यूहाः पाणिनीयाः इत्यस्याः परिभाषायाः अनित्यत्वे तु अनित्यत्वे च न बहुव्रीहौ इति सूत्रमेव ज्ञापकं। नाम इदं सूत्रमेव तत्र ज्ञापकं भवति इत्यर्थः। कथं ज्ञापकं भवति तदपि कथयन्नस्ति। तथा हि यदि अकृतव्यूहपरिभाषा सार्वत्रिकी स्यात्, एवं खलु। नाम एषा परिभाषा यदि सर्वत्र प्रवर्तेत तर्हि बहुव्रीहिविषये अपि युष्मद् स पितृस् इत्यादि लौकिकविग्रहवाक्ये अनुपसर्जनत्वस्य अर्थात् प्रधानत्वस्य बहुव्रीहिकालिकविनाशोन्मुखतया, तर्हि बहुव्रीहिसमासे तु तस्य अनुपसर्जनत्वं न भविष्यति, समासरूपं गृहीत्वा तु तस्य उपसर्जनत्वं भविष्यति, अर्थात् अप्रधानत्वं भविष्यति। विनाशोन्मुखतया सर्वनामत्वस्य अप्रसक्तत्वात्, तर्हि तु तत्र सर्वनामत्वस्य प्रसक्तिरेव नास्ति खलु। न बहुव्रीहौ इति नारभ्येत, तर्हि किमर्थं न बहुव्रीहौ इति सूत्रम् आरब्धव्यम्? एवं खलु। एतेनैव ज्ञायते यत् इदं सूत्रम् आरब्धं, तेनैव ज्ञायते यत् एषा परिभाषा अनित्या वर्तते। सम्यक् अग्रे कथयति अकृतव्यूहपरिभाषायास्तत्र प्रवृत्तेः, नाम अकृतव्यूहपरिभाषा यदि तत्र प्रवृत्ता स्यात् तर्हि प्रवृत्तेः भविष्यद् बहुव्रीहिकालिकविनाशोन्मुख अनुपसर्जनत्वं पुरस्कृत्य, नाम तत्र बहुव्रीहिकालिक नाम भविष्यत् नाम भविष्यति, बहुव्रीहिकालिक नाम बहुव्रीहिसमासकाले विनाशोन्मुखम् उपसर्जनत्वं, नाम यद् नाम तत् मुखम् अनुपसर्जनत्वं पुरस्कृत्य, नाम विनाशोन्मुखं यत् अनुपसर्जनत्वं वर्तते, नाम यत् उपसर्जनत्वेन परिवर्तितं भविष्यति बहुव्रीहिकाले, अपि च अनुपसर्जनत्वस्य उपसर्जनत्वसम्प्राप्तिः अथवा उपसर्जनत्वविधानमेव तस्य विनाशः खलु। अनुपसर्जनत्वं मुख्यत्वम्, उपसर्जनत्वं गौणत्वम् अतः कृत्वा कथयति अनुपसर्जनत्वं पुरस्कृत्य
तदलौकिकविग्रहवाक्ये नाम तस्य अलौकिकविग्रहवाक्ये सर्वनामत्वस्य अप्रसक्तत्वात् नाम सर्वनामत्वस्य प्रवृत्तिरेव न भवति इति कृत्वा न तन्निषेधाय नाम तस्य निषेधं कर्तुं न बहुव्रीहौ इति अर्थवत् नाम बहुव्रीहौ इति प्रयोजनयुक्तं न भवति इति आहत्य अत्र अभिप्रायः न बहुव्रीहौ इत्यस्य निषेधः एव व्यर्थः स्यात् इति आरब्धस्य निषेधस्य वैयर्थ्यं स्यात् अर्थात् न बहुव्रीहौ इत्यस्य सूत्रस्य वैयर्थ्यापत्तिः स्यात् यदि एषा परिभाषा नित्या स्यात्। किं प्रयोजनं तर्हि सूत्रस्य? तर्हि सूत्रारम्भेण एव ज्ञायते यत् एषा परिभाषा अनित्या वर्तते, सर्वत्र न प्रवर्तते इति भावः। सम्यक् अग्रे कथयति। न च बहुव्रीहिविषय अलौकिकविग्रहवाक्ये नाम यथा उदाहरणानि अस्माभिः उदाहृतानि एव त्वत्कपितृकः मत्कपितृकः तत्र कथयति न च बहुव्रीहिविषय अलौकिकविग्रहवाक्ये अकृतव्यूहपरिभाषाम् आश्रित्य नाम अकृतव्यूहपरिभाषाम् आश्रित्य सर्वनामत्वाभावः आश्रीयतां नाम सर्वनामत्वाभावो न भवति इति आश्रीयतां किं न बहुव्रीहौ इति सूत्रेण वाच्यं नाम तामेव परिभाषाम् आदाय सर्वनामत्वस्य अभावः खलु वक्तुं शक्यते न बहुव्रीहौ इति सूत्रं किमर्थम् अपेक्षितम् इति अपि यदि भवता पूर्वपक्षिणा उच्यमानं वर्तते तदपि न कथनीयम् कथयति तत्र आपत्तिं दर्शयति एवं सति अतिक्रान्तः भवकन्तम् अतिभवकान् इत्यादि न सिद्ध्येत् यदि तत्र सर्वनाम संज्ञायाः निषेधः भवता उक्ता तर्हि अतिक्रान्तं भवकन्तम् अतिभवकान् इत्यादौ अपि तद्वदेव सर्वनामसंज्ञायाः निषेधः अलौकिकविग्रहवाक्यवेलायां तत्र अकृतव्यूहपरिभाषायाः प्रवृत्तिद्वारा वक्तव्यः खलु तथा चेत् तस्य सिद्धिः भविष्यति वा अकजेव न भविष्यति सर्वनामसंज्ञायाः अभावे तर्हि अकजेव यदि न भविष्यति तर्हि अतिभवकान् इत्यादीनि अपेक्षितानि रूपाणि नैव सेत्स्यन्ति सम्यक् कथयति अग्रे अकृतव्यूहपरिभाषया तदलौकिकविग्रहवाक्ये अपि नाम तस्य अलौकिकविग्रहवाक्ये अपि सर्वनामत्वाभावेन अकचः प्रवृत्त्यभावे क्व अत्रैव अतिक्रान्तः भवकन्तम् इत्येव वदन्नस्ति नाम यत् समाधानम् अधुनैव उक्तं तदेव अग्रे विस्तरेण वदन्नस्ति तावदेव यन्मया उक्तं समाधानं पुनः पश्यन्तु अकृतव्यूहपरिभाषया तदलौकिकविग्रहवाक्ये अपि नाम तस्य नाम अतिभवकान् इत्यस्य अलौकिकविग्रहवाक्ये अपि सर्वनामत्वेन अकचः प्रवृत्त्यभावे सर्वनामत्वाभावेन अकचः प्रवृत्त्यभावे नाम सर्वनामत्वस्य तत्र अभावद्वारा नाम सर्वनामत्वमेव न भवति इति कृत्वा अकचः प्रवृत्तेः तत्र अभावे तस्य अतिक्रान्तः भवकन्तम् इत्यादि लौकिकविग्रहवाक्ये नाम लौकिकविग्रहवाक्यं यद् वर्तते तस्मिन् अतिभवकान् इति समासेऽपि च अपि च यत् समस्तपदम् अस्माभिः निर्मीयमाणं वर्तते निर्मास्यते अथवा अपेक्षितं यद् वर्तते अतिभवकान् इति तत्र समासेऽपि श्रवणं न स्यात् एषा अनिष्टता भविष्यति यदि इदं सूत्रं नारभ्येत अकृतव्यूहपरिभाषायाः च नित्यत्वं यदि स्वीक्रियेत तर्हि अग्रे कथयति एवञ्च बहुव्रीहिविषये अलौकिकविग्रहवाक्ये अकृतव्यूहपरिभाषायाः अप्रवृत्तिं सिद्धवत् कृत्य सर्वनामत्वनिषेधात् तदितरसमासविषये अपि अलौकिकविग्रहवाक्ये अकृतव्यूहपरिभाषायाः अप्रवृत्त्या सर्वनामत्वं विज्ञायते इति नाम तदेव न बहुव्रीहौ इति यत् सूत्रम् आरब्धं वर्तते तेन तत्र बहुव्रीहिसमासे अपि तदितरस्थले
नाम तत्पुरुषस्थलं यद् वर्तते एतत् किम् अतिभवकान् इति, एतादृशेषु सर्वत्रापि अलौकिकविग्रहवाक्ये अकृतव्यूहपरिभाषा न प्रवर्तते इति न प्रवर्तते इति सिद्धान्तः अत्र स्पष्टतया ज्ञातः भवति एतस्य सूत्रस्य आरम्भात्। तदेव अग्रे कथयन्नस्ति, एतदर्थमेव न बहुव्रीहौ इति सूत्रम् इत्यन्यत्र विस्तरः। एतदर्थमेव न बहुव्रीहौ इत्यस्य सूत्रस्य आरम्भः कृतः वर्तते इति अन्यत्र विस्तरेण, नाम अन्यस्मिन् ग्रन्थे उदग्रन्थे क्वचित् इतोपि विस्तरेण अयं विचारः उक्तः वर्तते। यद्यपि एषः विचारः, नाम अत्र अहं कथयामि, एषः विचारः सर्वोऽपि वस्तुतः व्यर्थः। कुतः? यथा अकृतव्यूहाः पाणिनीयः इति परिभाषा एव नास्ति वस्तुतः। एषा दीक्षितस्य कल्पना। यद्यपि भाष्यस्य कानिचन स्थलानि आदाय सः एतां परिभाषां प्रतिपादयति, परन्तु नागेशः एतां परिभाषां नाङ्गीकरोति, खण्डयति। अस्माभिरपि खण्डयिष्यते तत्र अग्रे, नाम सेदिवस् शब्दनिरूपणावसरे अत्र मूले एव तस्य खण्डनम् अथवा वैयर्थ्यं निर्मूलत्वं च वक्ष्यते। सम्यक्। तथापि ये दीक्षितानुयायिनः एतां परिभाषाम् अङ्गीकुर्वन्ति, तेषां मते एषा परिभाषा अनित्या वर्तते, नित्या नास्ति इति तत्र प्रतिपादयितुं न बहुव्रीहौ इति सूत्रम् आरब्धं वर्तते इति तेषां कृते इदम् उच्यते, अथवा तैः इदम् अयं सिद्धान्तः अत्र प्रतिपाद्यते इत्यर्थः। समीचीनम्। अग्रे किमपि कथयति पश्यन्तु। प्रत्याचख्यौ इति मूले पङ्क्तिः पठनीया। पश्यन्तु, अग्रिमां पङ्क्तिम् इदानीं पश्यामः। एषा जागरूकतया अवगन्तव्या, यतः एतत् पङ्क्तिव्याजेन अन्यत्रापि अस्माकम् एप्लिकेशन् भवति, नाम अन्यत्र सिद्धान्तेषु अपि अस्माकं स्पष्टता जायते। तत्रापि अस्माकं एकः, नाम सिद्धान्तस्य सार्वत्रिकत्वम् अस्माभिः अवगम्स्यते, न केवलमत्रैव अन्यत्रापि। अग्रिमया पङ्क्त्या विशिष्टः कश्चन सिद्धान्तः अस्माभिः पठ्यमानः वर्तते। कथयति, भाष्यकारस्तु त्वकत्पितृकः मकत्पितृकः इति रूपे इष्टापत्तिं कृत्वा एतत् सूत्रं प्रत्याचख्यौ। भाष्यकारः अर्थात् पतञ्जलिवर्यः तु अकचसहितं रूपमेव इच्छति। कुतः इच्छति? तथा तेन तेषां रूपाणां वाङ्मये दर्शनं कृतं स्यात्, अतः इच्छति। सूत्रकारः कुतः इच्छति? सूत्रकारेणापि तत्र अकचरहितस्य कप्रत्ययस्य एव दर्शनं कृतं स्यात् क्वचित् वाङ्मये। एतादृशस्थले किं कर्तव्यं तर्हि? सूत्रकारस्य वचनम् अङ्गीकर्तव्यं वा अथवा भाष्यकारस्य वचनम् अङ्गीकर्तव्यं वा? तद्विषये कथयिष्यते अग्रे। परन्तु एतां पङ्क्तिम् इतोपि सम्यक्तया अवगच्छामः। किं कथयति पश्यन्तु। भाष्यकारस्तु त्वत्कपितृकः मत्कपितृकः, क्षन्तव्यः, त्वकत्पितृकः मकत्पितृकः इति रूपे इष्टापत्तिं कृत्वा, नाम एतद्रूपद्वयम् एव तत्र अपेक्षितम् इति इष्टस्य आपत्तिं, नाम इष्टस्य तत्र आपत्तिं प्रकटय्य इष्टस्य प्राप्तिम् अत्र विवक्षितीकृत्य एतत् सूत्रं प्रत्याचख्यौ अर्थात् तत्र मूले तत्र व्याख्याता प्रत्याचख्यौ इत्यस्य अर्थं कथयति, निराकृतवान् इत्यर्थः। प्रत्याचख्यौ लिट् लकारस्य प्रयोगः भवति, एवं खलु। चक्षिङ् ख्याय, चक्षिणः ख्यायादेशः भवति,
तस्य लिटः रूपं चख्यौ प्रत्याचख्यौ नाम प्रत्याख्यानं कृतवान् अथवा निराकृतवान् निराकरणं कृतवान् नाम इदं सूत्रं नापेक्षितम् इति उक्तवान् सः सर्वान्ते सिद्धान्ततया न बहुव्रीहौ इति सूत्रस्य अपेक्षा नास्ति यतोहि त्वत्कपितृकः मत्कपितृकः इति प्रयोगाः नेष्यन्ते ये एतावता अस्माभिः साधिताः सूत्रकारस्य मते परन्तु त्वकतपितृकः मकतपितृकः इति अकचसहितानि एव रूपाणि अपेक्षितानि कुतः तानि च कथं लप्स्यन्ते तानि च लप्स्यन्ते तदा यदा तत्र सर्वनामसंज्ञायाः निषेधो न भविष्यति अलौकिकविग्रहवाक्ये युष्मदस्मद इत्यनयोः सर्वनामसंज्ञा भविष्यत्येव अतः एव कप्रत्ययस्य अपवादः अव्ययसर्वनाम्नामकच प्राक्टेः इत्यनेन अकच् तत्र भविष्यति अकचितु सति त्वकतपितृकः मकतपितृकः इत्येव रूपं भवति इति अस्माभिः पूर्वं पुनः पुनः श्रुतं पठितं च एवं खलु अतः सः एतस्य सूत्रस्य प्रत्याख्यानम् अर्थात् निराकरणम् अथवा खण्डनं कृतवान् नापेक्षितमिदं सूत्रम् इत्यर्थः तर्हि तत्र कथयति सूत्रभाष्ययोः उभयोरपि स्मृतित्व अविशेषात् विकल्पम् आशङ्क्याः नाम सूत्रकारस्य वचनस्य अपि अथवा सूत्रकारग्रन्थस्यापि स्मृतित्वं वर्तते स्मृतेः भावः स्मृतित्वं स्मृतीनां प्रामाण्यं खलु स्वीक्रियते तद्वत् अनयोः उभयोरपि प्रामाण्यं भवति खलु अनयोः स्मृतित्वम् इत्युच्यते नाम स्मृतितुल्यं प्रामाण्यम् अथवा स्मृतितुल्यं स्थानम् अनयोरपि उभयोः वर्तते सूत्रभाष्ययोः सूत्रं वर्तते न बहुव्रीहिः भाष्यं वर्तते इदं सूत्रं नापेक्षितम् तर्हि कथयति स्मृतित्व अविशेषात् नाम अनयोः स्मृतित्वे अविशेषः अस्ति नाम तादृशः विशेषः नास्ति यत् सूत्रस्य स्मृतित्वं नास्ति भाष्यस्य स्मृतित्वं नास्ति नाम उभयोः अपि प्रामाण्यम् ऋषिवचनत्वात् उभयोरपि वचनानां तत्र अस्माभिः तत्र आदरत्वेनैव स्वीकारः क्रियते अतः कथयति अविशेषविकल्प किं कथयति स्मृतित्व अविशेषात् विकल्पम् आशङ्क्याः नाम तर्हि उभयोः अपि यदि वचनयोः स्मृतित्वतुल्यप्रामाण्यं यदि वर्तते तर्हि तु विकल्पः अत्र समुत्पन्नः भवति खलु ऋषिः पाणिनिः न बहुरीहौ इति कथयति भाष्यकारस्तु न तथा न इदं सूत्रं नापेक्षितं त्वत्कपितृकः मत्कपितृकः इत्येवं रीत्या रूपाणि भवन्ति तर्हि अत्र विकल्पः खलु स्वीकर्तव्यः तर्हि अस्माभिः यतः तत्र स्वयं तादृशं विकल्पं सूत्रकारः एव ज्ञापयति शाकल्यस्य अयं लोपः अन्येषाम् आचार्याणां तु मते न अतः तत्र विकल्पेन यलोपः वलोपो वा भवति एवं खलु अत एव हर इह इति रूपद्वयं सिद्ध्यति तर्हि अत्रापि द्वाभ्यां मुनिभ्याम् एकस्य मुनेः मते न भवति बहुव्रीहौ सर्वनामसंज्ञा अपरस्य मुनेः मते तु पतञ्जलेः मते तु भवति अतः विकल्प एव कुतो नोच्यताम् तर्हि मत्कपितृकः त्वत्कपितृकः इत्यपि भवति मकत्पितृकः त्वकत्पितृकः
इत्यपि भवति इति एतादृशः विकल्पः एव अत्र स्वीकर्तव्यो वा इति आशङ्क्य, नाम एतादृशीम् शङ्कां पुरस्कृत्य आह कथयति ग्रन्थकारः। किं कथयति पश्यन्तु। यथोत्तरं मुनीनां प्रामाण्यम् इति मूले पश्यन्तु। यथोत्तरं मुनीनां प्रामाण्यम् इत्युच्यते। तत्र यथोत्तरम् इत्यत्र अव्ययीभावसमासः वर्तते। उत्तरम् अनतिक्रम्य यथोत्तरम् तत्र कथयति, नाम उत्तरोत्तरम् इत्यर्थः। तदेव तत्र अस्य वचनस्य व्याख्यानं करोति व्याख्याता। पश्यन्तु। सूत्रकारात् वार्तिककारस्य, सूत्रकारः कः? पाणिनिः, महर्षिः पाणिनिः। वार्तिककारस्य उभाभ्यां भाष्यकृतः इत्येवं मुनीनाम् उत्तरोत्तरस्य ग्रन्थस्य प्रामाण्यं पूर्वपूर्वस्य अप्रामाण्यमिति वैयाकरणसमयः इति भावः। एवं खलु? नाम कः भावः? तत्र सूत्रकारापेक्षया कात्यायनः अथवा वररुचिः ऋषिः यः वर्तते तस्य प्रामाण्यम् अङ्गीक्रियते। अनयोः द्वयोरपि अपेक्षया महाभाष्यकारः यद्वदति तद् अस्माभिः तस्य प्रामाण्यम् अस्माभिः स्वीक्रियते। परन्तु एतेन किमुक्तं, नाम पूर्वपूर्वस्य अप्रामाण्यं, नाम पूर्वतः, नाम पूर्वऋषिद्वयं यद्वर्तते तयोः अप्रामाण्यं भवति इति वैयाकरणसमयः इति भावना। इति वैयाकरणानां काचित् अवधारणा वर्तते, वैयाकरणानां कश्चन नियमः वर्तते। कैयटवचनं भवति इदं। किं? यथोत्तरं मुनीनां प्रामाण्यं। भाष्यकारवचनं न भवति, भाष्यस्य व्याख्याता वर्तते कैयटः, तदीयम् इदं वचनं भवति। एवं खलु? परन्तु वैयाकरणेष्वपि एतद्वचनमादाय क्वचिद् विवादाः दृश्यन्ते। कैयटः आगत्य पश्चात् कथयति। प्रथमः महाभाष्यकारः भर्तृहरिवर्यः, यस्य प्रथमभाष्यदीपिका इत्याख्या व्याख्या वर्तते, तस्य व्याख्यायामपि इदं वचनम् अस्ति वा इति तु द्रष्टव्यम्, अन्वेषणीयं। नास्ति इति वक्तुम् अहं धैर्यं न भजे, अन्वेषणीयं। परन्तु कैयटवचनमिदम् इति तु प्रसिद्धिः। धिन्वै कृण्व्यो रच इत्यत्र प्रायः तेन इदं वचनम् उक्तम्, अन्यत्रापि उक्तं। ततः आरभ्य एव अन्यैरपि तत्र सर्वैः वैयाकरणैः, विशिष्य नव्यैः अयं सिद्धान्तः स्वीक्रियते। आर्यसमाजे तावत् प्रसिद्धः व्याख्याता पण्डितयुधिष्ठिरमीमांसकवर्यः, सः एतत् सिद्धान्तं दूषयति। तस्यापि युक्तयः वर्तन्ते, अतः तस्य व्याकरणशास्त्रक इतिहास इत्याख्यः ग्रन्थः अस्माभिः यदि पठ्यते, तत्र तेन स्वयुक्तिभिः प्रतिपादितं वर्तते। नाम अयं सिद्धान्तः नाङ्गीकर्तव्यः। परन्तु बहूनि स्थलानि तादृशानि वर्तन्ते अपि यत्र येषां सिद्धान्तानाम् अपेक्षा भवति। यतोहि वस्तुतः पूर्वपूर्वमुनेः अप्रामाण्यं नाम कोऽभिप्रायः तत्र, सः अप्रामाणिकः ऋषिः इति न। अनन्तरं नाम उत्तरतः, नाम अग्रे विद्यमानः ऋषिः पूर्वऋषेः अपेक्षया प्रामाणिकः इति कृत्वा प्राक्तनऋषिः अप्रामाणिकः इति तत्र भावः न। परन्तु प्राक्तनऋषिणा अस्माकं कृते इङ्गितं कृतं,
एवं भवितुमर्हति, पश्यन्तु। तानि तानि क्षेत्राणि उक्तानि, विधानविषयाणि वा लोपविषयाणि वा, तानि तानि स्थलानि निर्दिष्टानि। तत्र काचित् न्यूनता वा अथवा किमपि इतोपि अनुसन्धानेन इतोपि किमपि भवन्तः प्राप्तुं शक्नुवन्ति यदि एतादृशं सर्वं पश्यन्ति, तर्हि तद् योजनीयं। तद् योजयितुं समर्थः द्वितीयः ऋषिः सम्पन्नः कात्यायनः अथवा वररुचिः। तेन वार्तिकानि लिखितानि। अतएव सूत्रेषु यद् उक्तं, यन्नोक्तं, यच्च दुरुक्तं, तत्सर्वमपि सः अनुसन्धानं कृत्वा अस्माकं सौकर्यार्थं वार्तिकानि लिखितवान्। एवं खलु? एताभ्याम् उभाभ्यामपि यदि किमपि त्यक्तम् अथवा किञ्चित् अन्यथा उक्तम् इति यदि अनुभूतं भाष्यकारेण, तर्हि तेन तत् इतोपि परिष्कृत्य लिखितम्। एषा एव अनुसन्धानपद्धतिः वर्तते खलु? एतेन च किं ज्ञायते? मानवः परिपूर्णः कदापि न। एते आसन् ऋषय एव, परन्तु आसन् तु मानवाः एव खलु? मानवः। अतः उत्तरोत्तरं यथा अस्माकं सविधे कालः समुपस्थितः भवति, तत् कालानुरोधेन, न केवलं व्याकरणशास्त्रे वा अन्यत्रापि, तत्कालानुरोधेन अस्माभिः अनुसन्धानं कर्तव्यं भवति। अतएव अनुसन्धानं जीवनस्य एकं मुख्यं क्षेत्रं भवति। इदमित्थन्तया तस्मिन्नेव सिद्धान्ते वयम् अविचलितैः यदि तिष्ठेम, तर्हि तु कदाचित् तत्त्वज्ञानं यथावन्न भवति। यतः परिवेशस्य बहिः दृश्यमानस्य लौकिकस्य परिवेशस्यापि स्थितिः सार्वकालिकी एकरूपत्वमादाय एव न तिष्ठति। तत्र भिन्नानि परिवर्तनानि भवन्ति शब्दविषये अपि। वस्तुतः अस्माभिः चर्चा अत्र शब्दविषये क्रियमाणा वर्तते। लोके अन्यान् विषयान् अपि पश्यामः, अन्यानि क्षेत्राणि अपि पश्यामः, तत्रापि परिवर्तनं स्वाभाविकं दृश्यते। परन्तु इदं तु वैशिष्ट्यं यद् अस्माकं शास्त्राणि सर्वस्मिन्नपि काले तत्र मार्गदर्शकानि भवन्ति। कदाचित् तेषां शास्त्राणां तत्तत् कालम् आदाय व्याख्याप्रकारः अथवा प्रसङ्गभेदेन तत्र अनुप्रयोगः भिद्येत, परन्तु इमानि शास्त्राणि सर्वात्मनापि सर्वस्मिन् काले उपयुक्तानि मानवस्य हिताय एव वर्तन्ते इत्यत्र तु नास्ति संशयः। अस्तु, अत्र विचारः आरब्धः नाम न बहुरीहो इति पाणिनेः ऋषेः अङ्गीकर्तव्यं वचनं वा अथवा भाष्यकारस्य वचनं तत्र अङ्गीकर्तव्यं वा इति चेत्, विशिष्य नव्यप्रपञ्चे पूर्वमुनेः अपेक्षया, नाम एतत् त्रिमुनि यत् वर्तते तस्मिन् पूर्वमुनेः अपेक्षया अनन्तरं विद्यमानस्य मुनेः वचनम् अस्माकं कृते प्रमाणभूतं भवति इति तत्र कृत्वा भाष्यकारस्य वचनमेव अस्माभिः अङ्गीक्रियते इति नव्याः अथवा कैयटादयः तथा ब्रुवन्ति। सम्यक् इत्यस्ति अत्र कश्चन विषयः। अग्रे कथयति, न च अकृतव्यूहपरिभाषायाः उक्तरीत्या अनित्यत्वज्ञापनार्थमेतत् सूत्रमिति वाच्यं। पूर्वम् अस्माभिः किं प्रतिपादितम्? एतत् सूत्रं भोः अकृतव्यूहपरिभाषा, तत्र अकृतव्यूहाः पाणिनीयाः इति या परिभाषा, तस्याः परिभाषायाः अनित्यत्वज्ञापनाय इदं सूत्रम् आरब्धं वर्तते। अतः अस्य सूत्रस्य प्रयोजनम् अस्ति इति पूर्वम् अस्माभिः प्रतिपादितं खलु। तत्र कथयन्नस्ति इत्यपि न च वाच्यं। कुतः कथयति? अकृतव्यूहपरिभाषायाः निर्मूलत्वस्य
नाम अस्याः परिभाषायाः मूलमेव किमपि नास्ति, वृथा एषा कल्पना दीक्षितेन कृता वर्तते। किमपि अस्याः मूले नास्ति। मूलं नाम किमपि प्रमाणं तत्र स्यात्, भाष्यकारेण वा वार्तिककारेण वा स्वयं सूत्रकारेण वा क्वचित् एषा परिभाषा ध्वनिता स्यात्, उक्ता स्यात्। परन्तु तथा नास्ति। एषा तु परिभाषा निर्मूलत्वं भजते। कथयति अकृतव्यूहपरिभाषायाः निर्मूलत्वस्य निष्फलत्वस्य च। अस्तु भवता कल्प्यते चेदपि अस्याः फलं किमपि नास्ति। कुतः? यतः एतया परिभाषया यद्भवान् साधयितुम् इच्छति तत्तु प्रकारान्तरेणापि सिद्ध्यति, तदग्रे वक्ष्यते। कथयति तदेव क्व वक्ष्यते तदेव तत् पुनः स्मारयन्नास्ति। किं निष्फलत्वस्य च हलन्ताधिकारे सेदिवस् शब्दनिरूपणावसरे, सेदिवस् इति शब्दः तत्र एकः पठिष्यते। तस्य निरूपणावसरे अपि च समर्थानां प्रथमाद्वा तद्धितानाम् आरम्भे सूत्रम् अधिकारसूत्रं महाविभाषा विधायकं सूत्रं पठ्यते। समर्थानां प्रथमाद्वा इत्यत्र च वक्ष्यमाणत्वात् एतत्स्थलद्वये वयं कथयिष्यामः कथं एषा परिभाषा निष्फला निर्मूला अनपेक्षिता च वर्तते। अतः एषा अनपेक्षिता निष्फला निर्मूला च वर्तते। तर्हि अस्याः अनित्यत्वज्ञापनेनापि किं प्रयोजनं? तर्हि अस्याः अनित्यत्वज्ञापनाय न बहुव्रीहौ इति सूत्रम् आरब्धव्यम् इत्यपि नास्ति। अतः सर्वात्मना इदं सूत्रं नापेक्षितं महाभाष्यकारस्य मतं पुरस्कृत्य इदम् अत्र प्रतिपाद्यमानं वर्तते। किञ्च मित्राणि, सूत्रकारस्य एकमेव सूत्रं न, बहूनि सूत्राणि तत्र प्रत्याख्यातानि वर्तन्ते भाष्यकारेण। अपि च इदम् अत्रैव न, नाम व्याकरणे एव न, शास्त्रान्तरेपि एवं भवति। भाष्यकाराः मूलऋषेः बहूनि वचनानि, नाम इदं वचनं नास्ति चेदपि चिन्ता नास्ति, प्रकारान्तरेणापि वयम् अत्र सिद्धिं कर्तुं शक्नुमः इति अभिप्रायेण तेषां सूत्राणां प्रत्याख्यानं कुर्वन्ति। परन्तु तेन तद् अनपेक्षितं सूत्रमपि निष्प्रयोजकम् इति न भवति। तदपि अस्माभिः बुद्धौ स्थापनीयम् अवश्यम्। एतेन पूर्वऋषिः अवरः अनभिज्ञः इति न भवति अस्माकं दृष्टिः। अस्माकं दृष्टिः का भवति? भोः, तेन अस्तु अनपेक्षितं वचनं वा उक्तं, तद् अनपेक्षितं वचनम् उक्त्वा अस्माकं कृते चिन्तनाय अवसरः दत्तः, अस्माकं बुद्धिवैशिद्ध्याय चिन्तनं भवतु, एतत् चिन्तयेयुः, अनुसन्धानं कुर्युः इति कृत्वा तेन कश्चन अवसरः दत्तः। अत एव महाभाष्यकारः महर्षिः पतञ्जलिः स्वयं कथयति वृद्धिरादैचि इति सूत्रे भाष्ये किम्? शुचावकाशे प्राङ्मुखः दर्भपवित्रपाणिः आचार्यः महता प्रयत्नेन सूत्राणि प्रणयति स्म। ततः किं कथयति पश्यन्तु, अवधानं कुर्वन्तु। तत्राशक्यं वर्णेनाप्यनर्थकेन भाव्यम्। किं पुनर्यथा सूत्रेण, नाम तत्र तस्य एकः वर्णः अपि अनर्थकः नास्ति, एकोऽपि वर्णः अनर्थकः नास्ति। यदि कोऽपि कथयति इदं सूत्रमेव अनर्थकम् अस्ति, तत्तु न युज्यते। अहं तु तस्य एकमपि वर्णम् अनर्थकं न पश्यन्नस्मि इति स्वयं महर्षिः पतञ्जलिः कथयति। तर्हि सूत्रं वा कुतः अनर्थकं स्यात्? अपि च अत एव तत्र पारायणादौ तदेव, अपि च सूत्रस्य एवं रीत्या इदं सूत्रम् अपेक्षितं वा न वा इति एतादृशचिन्तनादौ च अदृष्टं प्रयोजनं महाभाष्यकारेण स्वीक्रियते सूत्राणां। तददृष्टं प्रयोजनं किं? नाम भोः, एतत् चिन्तनेन भवतः बुद्धेः विकासः एव तत्र। चिन्तय एकवारं, सूत्रकारेण यदुक्तं तद् आलोडय, सम्यगस्ति वा न वा इति। तत्र बुद्धिं कुरु, तदा पश्य कथं भवतः बुद्धेः विकासः तत्र भविष्यति। बुद्धेः च विकासः कुतः? विद्यानां समर्जनाय। विद्यानाम् अर्जनं किमर्थं? धर्माचरणाय। धर्माचरणं कुतः? मोक्षसम्प्राप्त्यै इति एतदर्थं शास्त्राणि पठ्यन्ते पाठ्यन्ते च तपस्विभिः ऋषिभिः
महापुरुषैश्च। अस्तु। तर्हि किम् उक्तवान्? हलन्ताधिकारे सेदिवशब्दनिरूपणे समर्थानां प्रथमाद्वा इत्यत्र वक्ष्यमाणत्वात्। नाम तत्र वक्ष्यते, नाम एषा परिभाषा नापेक्षिता इति तत्र वक्ष्यते, तत्र प्रतिपादयिष्यते अस्माभिः इति। तर्हि एतावान् विचारः वस्तुतः न बहुव्रीहौ इति सूत्रस्थः भवति। इदानीं न बहुव्रीहौ इत्यस्य सूत्रस्य व्याख्यावसरे व्याख्यायां या परिभाषा अस्माभिः मुहुर्मुहुः श्रुता अर्थात् पुनः पुनः श्रुता, संज्ञोपसर्जनीभूता सुनसर्वादयः इति, सा इदानीमग्रे पठ्यमाना वर्तते। संज्ञोपसर्जनीभूता सुनसर्वादयः, सम्यक्। अस्याः अवगमनम् इदानीम् अस्माभिः विस्तरेण करिष्यते। यद्यपि सामान्यार्थः पूर्वं श्रुतः, विशेषेण अधुना श्रोष्यते। आदौ परिभाषा नास्ति, वार्तिकमिदं वर्तते। आदौ अस्य वार्तिकस्य पदच्छेदं पश्यामः। संज्ञोपसर्जनीभूताः इति तत्र प्रथमाविभक्तेः बहुवचनान्तं रूपं भवति। संज्ञा च उपसर्जनीभूताश्च, संज्ञोपसर्जनीभूताः, एवं खलु। इतरेतरयोगद्वन्द्वसमासः। तु इति अव्ययं भवति, न इत्यपि अव्ययं भवति। सर्वादयः प्रथमाविभक्तेः बहुवचनान्तं भवति। सर्वादयः, सर्वः आदौ येषान्ते सर्वादयः इति। समीचीनं। तर्हि तत्र किमुच्यते चेत्, उपसर्जनीभूताः इत्यस्यापि विग्रहः ज्ञातव्यः। संज्ञा च उपसर्जनीभूताश्च इति खलु उक्तम्। अनुपसर्जनम् उपसर्जनं भवति, उपसर्जनी भवति, अथवा अनुपसर्जनम् उपसर्जनभूतम्, अभूततद्भावे च्युप् प्रत्ययः अत्र वर्तते। सम्पद्य कृभ्वस्ति योगे सम्पद्यकर्तरि च्विः इत्यत्र वयम् अग्रे पठिष्यामः। तत्र वार्तिकमेकं पठ्यते, अभूततद्भावः, अभूततद्भावे इति वक्तव्यं। तत्सर्वम् अग्रे पठिष्यते। सद्यः उपसर्जनयुक्ताः, नाम उपसर्जनत्वं येषाम् अस्ति शब्दानां, सर्वादिगणे पठितानां, तेषां सर्वनामसंज्ञा न भवति। अपि च संज्ञाशब्दाः यदि भवन्ति एते सर्वादयः, तदापि एतेषां सर्वनामसंज्ञा न भवति इति वार्तिकस्य अस्य अर्थः ज्ञातव्यः। एवं खलु। सर्व इति कस्यचित् नाम वर्तते, तर्हि तस्य सर्वनामसंज्ञा न, एवं खलु। उपसर्जनत्वं यदि समासशक्तिकारणात् एतेषां तत्र सर्वादिगणे पठितानां शब्दानां भवति, तदापि एतेषां सर्वनामसंज्ञा न भवति। वक्ष्यते, अग्रे वक्ष्यते। उदाहरिष्यते, उदाहरणं प्रस्तौष्यते। संज्ञात्वेन एतेषां सर्वनामसंज्ञा न भवति इति तस्यापि उदाहरणं प्रस्तौष्यते मूले एव। उपसर्जनीभूताः यदा एते सर्वादिगणे पठिताः शब्दाः भवन्ति, तदापि एतेषां सर्वनामसंज्ञा न भवति इत्यस्यापि उदाहरणम् अग्रे वक्ष्यते। ततः पूर्वम् एतद् वार्तिकविषये केचन विशेषाः मूले व्याख्यायां च उच्यमानाः वर्तन्ते, ते श्रोतव्याः, ज्ञेयाश्च। कथयति, आधुनिकसङ्केतसंज्ञा, एवं खलु। यथा रामः, श्यामः, कृष्णः
इति संज्ञाः श्रूयन्ते खलु लोके। तद्वत् सर्व इत्यादि शब्दाः याः वर्तन्ते, ये वर्तन्ते, तेऽपि संज्ञात्वेन श्रूयन्ते लोके। कथयति आधुनिकसङ्केतः संज्ञा खलु। नाम अधुना यः सङ्केतः क्रियमाणः वर्तते, आधुनिकः नाम इह काले यः सङ्केतविशेषः क्रियमाणः वर्तते, सः संज्ञा इत्युच्यते। नाम अभिधानम्, आख्या, कस्यचित् नाम इत्यर्थः। तत्र कथयति अन्यविशेषणत्वेन, इदानीम् उपसर्जन संज्ञाविषये तु उक्तवान्, उपसर्जनविषये कथयन्नस्ति अग्रे। अन्यविशेषणत्वेन स्वार्थोपस्थापकम् उपसर्जनम् इत्युच्यते। नाम उपसर्जनं नाम किम् इति कथयन्नस्ति अधुना। नाम सर्वादयः एते शब्दाः यदा अन्यस्य विशेषणत्वेन, सः अन्यः कः? विशेष्यः अथवा विशेष्यं किमपि, तस्य विशेषणत्वेन स्वार्थोपस्थापकं, स्वस्य अर्थस्य उपस्थापकम् उपसर्जनं भवति। नाम उपसर्जनं नाम किं? तद् प्रधानं न भवति। प्रधानं नाम विशेष्य विशेषणयोः मध्ये विशेष्यं प्रधानं भवति, विशेषणं तु गौणं भवति। एवं खलु? यदा विशेष्यम् अस्ति चेत् विशेषणं खलु। विशेषणम् अस्ति अतः विशेष्यं भवति इति न भवति, विशेष्यस्य प्राधान्यं भवति। तर्हि अत्र किमुच्यते? अन्यविशेषणत्वेन, नाम उपसर्जनम् एतस्य परिभाषा उच्यमाना वर्तते। अपि च अत्रैव ज्ञातव्या एषा परिभाषा। यतः समग्रेपि व्याकरणे अग्रे उपसर्जनत्वमादाय अनुपसर्जनत्वमादाय च चर्चा भविष्यति, पुनः पुनः भविष्यति। अतः उपसर्जनं नाम किं, तद् अत्रैव द्रष्टव्यं, स्मर्तव्यं च पुनः पुनः। अन्यविशेषणत्वेन स्वार्थोपस्थापकम् उपसर्जनं भवति। नाम स्वस्य अर्थस्य उपस्थापकं तु भवति, परन्तु अन्यविशेषणत्वेन, अन्यस्य कस्यचित् विशेषभूतस्य शब्दस्य विशेषणत्वेन यदा तत्र कोऽपि शब्दः अथवा यः कोऽपि स्वस्य अर्थस्य उपस्थापकं भवति, तदा तद् उपसर्जनं भवति, अर्थात् गौणं भवति, मुख्यं न भवति। न उपसर्जनम् अनुपसर्जनं तत्तु मुख्यं भवति। एवं खलु? न सर्वादयः, नाम संज्ञोपसर्जनीभूतास्तु न सर्वादयः इति खलु उच्यते। तर्हि न सर्वादयः इत्यस्मिन् विषये कथयति व्याख्याता। सर्वादिगणे पठिताः न भवन्ति इत्यर्थः। नाम ते सर्वादिगणे सन्ति इति न भवति। कस्यचित् नाम वर्तते सर्व, विश्व, तर्हि सः सर्वशब्दः, सः न विश्वशब्दः च यः कस्यचित् नामभूतः, कस्यचित् संज्ञाभूतः वर्तते, आधुनिकसङ्केतत्वेन व्यवह्रियमाणः वर्तते, कोऽपि उत्पन्नः तस्य नामकरणं सर्व इति कृतं, तर्हि सः संज्ञाशब्दः यः सर्वादिगणे पठितः सर्व इति शब्दवत् दृश्यते, तद्वदेव दृश्यते, परन्तु सः सर्वादिगणे पठितः न भवति। अपि च उपसर्जनीभूताः अपि ये शब्दाः, नाम गौणाः, नाम अन्यस्य विशेषणभूताः सन्तः स्वार्थस्य उपस्थापनं कुर्वन्ति कथञ्चित्, तादृशः अपि एते सर्व इत्यादयः शब्दाः सर्वादिगणे न सन्ति इत्येव मन्तव्यम्। सम्यक् इति एतावदुक्त्वा अग्रे कथयति। नाम इति परिभाषायाः अर्थम् उक्तवान् एतावता। संज्ञा का भवति, उपसर्जनं किं भवति इति बोधितवान्। तदनन्तरं परिभाषार्थं कृतवान्। नाम तादृशाः एते सर्वादयः तत्र नाम सर्वादिगणे न सन्ति इत्येव चिन्तनीयम्। यदा एते संज्ञाशब्दाः न भवन्ति, अनुपसर्जनभूताश्च भवन्ति, तदा एव एते सर्वादिगणे सन्ति इत्येव मन्तव्यम् इति उच्यते। सम्यक्।
एतस्य वार्तिकस्य कथने बीजं किम् इति अग्रे वक्ष्यते। तद् वयम् अग्रिमे पाठे पठिष्यामः। अद्य तावत् अयं पाठः अत्रैव अस्माभिः उपसंह्रियते। अत्रैव मङ्गलं वयं करिष्यामः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे 40 पाठः अथवा 40तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।